श्री नंदी सूत्रनी प्रथम सज्जय जयई जगजीवजोणी वियाणवो जगगुरु जगानन्दो जगन्नाहो जगबन्धु जययी जगप्यामवो भयवं जयई सुयाणं पभवो तीर्थयराणम् अपचिमो जयी जय गुरुलोगाणं जयी महप्पा महावीरो भद्रं सव जग्गु जयगस भद्रं जिणसवीरस भद्रं सुरासुरनमं सीयस भद्रं दूयरयस गुणभवणा गहन सुयरयण भर्यदंशनविशुद्धरथा गा सङ्घनयर भदन्ते अखण्डचरितपागारा तव तुम्बरगस नमो समत् पारियल्लस अफडिचकस जवो चक्कस सङ्घचक्रस सील शीलपडागुषीयस तव जुत्तस सङ्गरहस भगवो सिज्जाय सुनन्दिगोषस्स कमरय जलोहविणिगयस सूयरयणदीहनालस पञ्चमह्वयथीरकणियस गुणाकेसरालस सावगजनमहुवरिपरिवुड्डस जिणसूरतेयबुद्धस् सङ्घपौमस भदं समणगणसहस्र पत्स तव संजममियलञ्छणा अखिरीय राहु स नीचं जय सङ्घचन्द निमल समत्त्वविशुद्धजुणहागा परतिथियगहपह न तव देयदित्तलेशस् नाणुजोयस जये भद्रं दमसङ्गसूरस भद्रं दिवेला परिगयस सज्जाय जोगमगरस अखो हस भगवो सङ्गसमुद्दः सरुन्दस्स समदं गाध पीडस मेहलागस चामीयरमेहलागस् नियमोषियकणयशीलाय लु जल जलन्तचित्तकूडस नन्दनवणमणहर सुरभिशिलगन्धुदुमाय स जीवदया कंदरु। मुनिवर दरियमुनिवरमैन्दयिणस हे ऊषयधाउ उपगलन्त रयणादित्तो स हि गुहस्स संवरवरजलपगलीय उज्जरपविरायमाणहारस् सावगजनपौररवन्त मोरनचन्तकुहरस् पवर मुनिवर फुरन्त विज्जु जलन्त सिहरस विविह गुणकप्परुखग फरबरकुसुमाौलवणस नाणावररयणा दीपन्तकन्तवेरूलियविमलचूलस वन्दामि वीणयपणौ सङ्गमहामन्दरगिरिस गुणरयणो जलकडयम् शीलसुगन्धि तव मण्डि उदेशं सुयबारसङ्घशिहरं सङ्गमहामन्दरं वन्दे नयरहचकपौमे चन्दे सूरे समुद्दमे रुमि जोवमि जयिषयम् तमसङ्गगुणायरं वन्दे वन्दे उषभम् अजीयम् शम्भवमभिनन्दनसुमयिपौमप्पः सुपासं शशिपुह्फदन्तशीयल सिज्जं संवासुपूज्यं च विमलमणं तयधमं सन्तिं कुन्थुमरं च मल्लिं च मुनिसुवयनं मिनेमिं पाशं तः वधमाणं च परमित्थ इन्दभूयि ीये पुणोयि अग्निभूति तैयेयवा भूय तौ वियते सुहम्मेय सुहम्येय पुत्ते अकम्पिये चेव अयलभायाय मे अज्जेयपहासे गणहराहुन्ति वीरस निवूयिपः पहसासनयम् जय ईषयसवभावदेशणयं कूसमयमयनासनयं जिनिन्दवरवीरशासनयम्